नमस्तुमात्मने रायमांतरकान् घोरा दिव्य ज्योतिर्नमोस्तुते ओम सहस्रईरुषा पुरुषः सहस्राक्ष सहस्रपादो स्वभूमिं विष्णुदोरुद्वाच्यरिष्टदिशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्चतुभ्यम् उदामृतत्वे श्रीशानः यदन्नेनादिरोहते वेदावानस्मै मातो येदावानस्मै मातो जाया कृष्णपूरुषः पादोऽस्यैष्टभूतानि तदादस्संवृतम् कृपाधूतम् उदयपुरुषः पादोऽस्यः भवात्पुरः ततो विष्णुङ्ग्रामतो शासनानशनयभे तस्माद्भीराजायत विराजोऽधिपुरुषः सजातोऽद्यविच्युता पञ्चाभूतिपदो पुरः तत्पुरुषेण औषा देवायज्ञपदन्वदाः वसन्तोऽस्य श्रीराज्यं न ग्रीष्म इदमश्चरौतमे सप्तास्यासं वरिदयः त्रिसप्तासमिदः कृत्वा देवायज्ञं तन्वानः अबुद्धं पुरुषं वशं न त्वं यज्ञं वृषे प्रोक्षन् पुरुषं जातमग्रताः तेन देवायन्ता साध्या ऋषेष्टे तस्माद्यज्ञात् सर्वभूतः समृद्धं वजुराज्यं न पशुङ्गुस्तापुष्टक्रे वायुव्या अरण्याङ्ग्राम्याष्टमे तस्माद्यज्ञात् सर्वभूतः अर्जुसामानजिज्जीवे जन्धागं सिद्धिरे तस्माद् यजुस्मजायत तस्मादुष्माजायत एके चोभयादतः गावो युवजिग्नरे तस्माज्जात अजावयः तस्माज्जात अजावयः यदुपुरुषं वदकलिदाभिकल्पयन्न मुकञ्चमस्य कौ बाहोरूपादाष्टैते ब्राह्मणो सुमुखमासीन् बाहोराजन्यं कृत्वा ओरोदस्य द्वैष्वः पद्यागुं शूद्रोऽजायताः चन्द्रामा मानासो जातः चक्षो सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाध्वायुरजायतानाभ्य आसीदन्तरिक्षं न श्रीविष्णोऽद्यौ समवर्तत पद्यां भूमिर्दशिश्रोत तदा लोकागुम्मकल्पयन् वेदाहमेतं पुरुषं हन्तं न आदित्यपुरणं तमस्तु भारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वापि बाधानेस्ते प्रजापतिष्ठति गर्भयन्तः अजायमानो बहुधा विजायते तस्य दीना परिजानन्ति योने मरीचीनां मदमिच्छन्ति वेदसः यो देवेभ्यो आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मया रुचं ब्राह्मम्